इदं प्रवक्ष्यामि कुण्डली चेतनादिकम् सहस्रनाम सकलम् कुण्डलिन्या प्रियं सुखम् अष्टोत्तरं महापुण्यम् साक्षात् सिद्धिप्रदायकम् तव प्रेम वशेनैव कथयामि शृणुष्व तत्। विना यजनयोगेन विना ध्यानेन यत्फलम् तत्फलं लभते सद्यो विद्याया सुकृपा भवेत्। या विद्या भुवनेशानि त्रैलोक्य परिपूजिता सा देवी कुण्डली माता त्रैलोक्यं पाति सर्वदा। तस्या नाम सहस्राणि अष्टोत्तरशतानि च श्रवणात् पठनान् मन्त्री महाभक्तो भवेदिह। एहिकेन भवेन्नाथ जीवन्मुक्तो महाबली। कान्तं प्रवक्ष्यामि कुण्डली चेतनादिकम् सहस्रनाम सकलम् कुण्डलिन्या प्रियं सुखम् अष्टोत्तरं महापुण्यम् साक्षात् सिद्धिप्रदायकम् तव प्रेम वशेनैव कथयामि शृणुष्व तत्। विना यजनयोगेन विना ध्यानेन यत्फलम् तत्फलं लभते सद्यो विद्याया सुकृपा भवेत्। या विद्या भुवनेशानि त्रैलोक्य परिपूजिता सा देवी कुण्डली माता त्रैलोक्यं पाति सर्वदा। तस्या नाम सहस्राणि अष्टोत्तरशतानि च श्रवणात् पठनान् मन्त्री महाभक्तो भवेदिह। एहिकेन भवेन्नाथ जीवन्मुक्तो महाबली। कान्तं प्रवक्ष्यामि कुण्डली चेतनादिकम् सहस्रनाम सकलम् कुण्डलिन्या प्रियं सुखम् अष्टोत्तरं महापुण्यम् साक्षात् सिद्धिप्रदायकम् तव प्रेम वशेनैव कथयामि शृणुष्व तत्। विना यजनयोगेन विना ध्यानेन यत्फलम् तत्फलं लभते सद्यो विद्याया सुकृपा भवेत्। या विद्या भुवनेशानि त्रैलोक्य परिपूजिता सा देवी कुण्डली माता त्रैलोक्यं पाति सर्वदा। तस्या नाम सहस्राणि अष्टोत्तरशतानि च श्रवणात् पठनान् मन्त्री महाभक्तो भवेदिह। एहिकेन भवेन्नाथ जीवन्मुक्तो महाबली। कान्तं प्रवक्ष्यामि कुण्डली चेतनादिकम् सहस्रनाम सकलम् कुण्डलिन्या प्रियं सुखम् अष्टोत्तरं महापुण्यम् साक्षात् सिद्धिप्रदायकम् तव प्रेम वशेनैव कथयामि शृणुष्व तत्। विना यजनयोगेन विना ध्यानेन यत्फलम् तत्फलं लभते सद्यो विद्याया सुकृपा भवेत्। या विद्या भुवनेशानि त्रैलोक्य परिपूजिता सा देवी कुण्डली माता त्रैलोक्यं पाति सर्वदा। तस्या नाम सहस्राणि अष्टोत्तरशतानि च श्रवणात् पठनान् मन्त्री महाभक्तो भवेदिह। एहिकेन भवेन्नाथ जीवन्मुक्तो महाबली। कान्तं प्रवक्ष्यामि। कुण्डली चेतनादिकम् सहस्रनाम सकलम् कुण्डलिन्या प्रियं सुखम् अष्टोत्तरम् महापुण्यम् साक्षात् सिद्धिप्रदायकम् तव प्रेम वशेनैव कथयामि शृणुष्व तत्। विना यजनयोगेन विना ध्यानेन यत्फलम् तत्फलम् लभते सद्यो विद्याया सुकृपा भवेत्। या विद्या भुवनेशानी त्रैलोक्य परिपूजिता सा देवी कुण्डली माता त्रैलोक्यं पाति सर्वदा। तस्या नाम सहस्राणि अष्टोत्तरशतानि च। श्रवणात् पठनान् मन्त्री महाभक्तो भवेदिह देहिकेन भवेन्नाथ जीवन्मुक्तो महाबली।